सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं वन्दे संस्कृतमातरं। शुभसायं सर्वेभ्यः। वयं पुटसङ्ख्या अस्ति 128 128 तत्र समास तत्पुरुषसमासभेदान् पठन्तः स्मः। तत्र प्रथमा तत्पुरुषः, द्वितीया तत्पुरुषः, तृतीया तत्पुरुषः, चतुर्थी तत्पुरुषः तावत्पर्यन्तं विषयः समाप्तः। यदि भवतां कस्यापि प्रश्नः अस्ति प्रष्टुं शक्नोति। चतुर्थी तत्पुरुषसमासपर्यन्तं कस्यापि प्रश्नः अस्ति महोदय? तृतीया तत्पुरुष विषये नखै भिन्नः कर्मणि अस्ति, हरित्रातः कर्तरि अस्ति इति कथं पुनरेकवारं वदतु महोदय विवरणं। रक्षितः हरिः, रक्षति इति क्रियापदस्य कर्ता कः अस्ति? रक्षितः हरिः, रक्षितः त्रातः इत्यत्र त्राति रक्षति इति क्रियापदं। त्राति इति क्रियापदस्य कर्ता कः भवितुमर्हति? नमस्कारः महोदय। अस्तु अस्तु, कक्षा यदा भवति मध्ये कृपया न वदन्तु सर्वेपि। हरिः एव त्रातः। तर्हि हरिणा इति तृतीया विभक्तिः, कर्तुः तृतीया। नखैः भिन्नः इत्यत्र नखाः स्वयं कस्यापि कर्तनं कर्तुं शक्नुवन्ति वा? न। तर्हि भेदनक्रियायां नखः कर्ता वा साधनं वा? कारणमेव, साधनमेव। अतः साधने तृतीया अस्ति। हरिणा त्रातः इत्यत्र कर्तरि तृतीया। प्रयोगः कर्मणि प्रयोगः, तत्र कर्तरि प्रयोगः इत्यादि प्रयोगाः भिन्नाः। तत् प्रयोगं त्यजतु। तृतीया विभक्तिः कर्तरि अपि भवति, करणे साधनेपि तृतीया भवति। हरिणा त्रातः इत्यत्र हरिः कर्तृपदं, कर्तरि तृतीया। नखैः भिन्नः इत्यत्र नखः साधनानि सन्ति, उपकरणमस्ति, अतः करणे तृतीया इति भेदः। करणे तृतीया, अवगतं। व्यासेन विरचितं, व्यासः कर्ता अस्ति, अतः व्यासविरचितं कर्तरि तृतीया। कालिदासः कर्ता, कालिदासेन प्रणीतं, कालिदासप्रणीतं कर्तरि तृतीया। छुरिकया कर्तितं, छुरिका कर्तितं, छुरिका साधनमस्ति, साधने तृतीया। एवं भेदः। धन्यवादः। अस्तु अस्तु। अन्यः कोऽपि प्रश्नः अस्ति कस्यापि? इदानीं पञ्चमी तत्पुरुषसमासस्य आरम्भं वयं कुर्मः। प्रथमा, द्वितीया, तृतीया, चतुर्थी इत्यत्र चतुर्थी तत्पुरुषपर्यन्तं पठितवन्तः। पूर्वपदं चतुर्थ्यां भवति, उत्तरपदम् अन्यपदं भवति, तत्र तत्पुरुषसमासः भवति। द्वितीयपदस्य अर्थः प्रधानः भवति इति वयम् उत्तरपदार्थप्रधानः इति वयं पठितवन्तः। इदानीं पञ्चमी तत्पुरुषसमासस्य आरम्भं कुर्मः। पुटसङ्ख्यां पुनः वदामि। 28+100 128 पुटसङ्ख्या। एकवारं पश्यामः सर्वेपि। पूर्वपदं पञ्चम्यां भवति, उत्तरपदं भयं, भीतः, भीतिः, भीः। एतानि 4 पदानि सन्ति। एतादृश अर्थेषु यद् उत्तरपदं भवति तत्र पूर्वपदं पञ्चम्यां यदा भवति इत्युक्ते भयस्य हेतुः, भयस्य यत् कारणमस्ति तस्मात् समासः भवति। सः समासः पञ्चमी तत्पुरुषसमासः। मम बहु भयमस्ति, तत् भयं चोरस्य कारणेन अभवत्, अतः एतद् भयं चोरात् भयं, चोरभयम्। अत्र चोरभयं
यस्य समीपे धनं भवति तस्य भवति। तत्र अस्ति किं भयमेव अस्ति। भयस्य हेतुः चोरः। बहिः गन्तुं वयं न शक्नुमः। किमर्थं? भयकारणेन। तद् भयमस्ति अस्माकं मनसि, किन्तु तत् भयं चोरस्य कारणेन भवति, सर्पस्य कारणेन भवति, अथवा व्याघ्रस्य कारणेन भवति, शत्रुकारणेनापि भवति। कस्यापि कारणं, तत् कारणं हेतुः इति उच्यते। अतनि वलन इति पञ्चमी विभक्तौ भवति तेलुगुभाषायां। तत् पञ्चम्यां विद्यमानं पदं भयं, भीतिः, भीतः, भीः इत्यादि शब्दाः सन्ति। तैः सह पञ्चम्यन्तं, पूर्वपदं पञ्चम्यां भवेत्, तद् उत्तरपदेन सह भयं, भीतिः, भीतः, भीः इति शब्दैः सह समासं प्राप्नोति इति पञ्चमी तत्पुरुषस्य लक्षणमस्ति। उदाहरणं पश्यन्तु। चोरात् भयं, चोरभयम्। इदानीं धनिकस्य भयमस्ति, तत् कीदृशं भयं? चोरकारणेन जातं भयम्। अत्र चोरभयम् इति शब्दस्य अर्थः अस्ति भयमेव, न तु चोरः। अतः उत्तरपदार्थप्रधानः पञ्चमी तत्पुरुषः इति अस्माभिः स्वीकरणीयम्। यदि सः तत् भयं चोरस्य अस्ति तर्हि षष्ठी तत्पुरुषः भवितुमर्हति। किन्तु अत्र कारणे एव पञ्चमी तत्पुरुषसमासः, न तु सम्बन्धार्थे। अतः पञ्चमी विभक्तौ पूर्वपदं भयं चोरभयम् इति वदति। क्षम्यतां, तद् षष्ठी तत्पुरुषविषयं किञ्चित् कालं त्यजामः। चोरस्य अर्थस्य प्राधान्यम् अत्र नास्ति। चोरकारणेन भयम् इत्यर्थः। व्याघ्रात् भीतः जनः, భయపడినాడు, భయపడిన వ్యక్తి. ఎవరి చేత భయపడిన వ్యక్తి? సర్పము చేత భయపడిన వ్యక్తి. అత్ర భీతః ఇత్యుక్తే యః భీతిం ప్రాప్తవాన్ సః వ్యాఘ్రభీతः। వ్యాఘ్రకారణాత్ యః భీతः సः వ్యాఘ్రభీతः। भीतिः इत्युक्ते पुनः भयं। भीतः भीतिः अनयोः मध्ये भेदः अस्ति। भीतः इत्युक्ते कर्ता, भीतिः इत्युक्ते भयं। भयं, भीतिः, भीः एते त्रयः अपि शब्दाः समानवाचकाः। भीतः इत्युक्ते भयपडिन व्यक्ति, कर्ता। पश्यन्तु, सर्पात् भीतिः सर्पभीतिः, वृश्चिकात् भीः वृश्चिकभीः। इदानीं चोर, सर्प, वृश्चिक इति पदानि विहाय अन्यपदमपि योजयित्वा अत्र समासं वयं कर्तुं शक्नुमः। यथा अध्यापकभीतः, छात्रभीतः, एवं विद्युद्भीतः। विद्युत्कारणेन यः भीतः भवति सः विद्युत्भीतः। एवं कारणं यस्य हेतुः पञ्चम्यां भवति, उत्तरपदं भयं, भीतिः, भीतः, भीति पदं भवति, तत्र पञ्चमी तत्पुरुषसमासः। तत् भयस्य कारणं भवेत् पूर्वपदम् इति एतस्य अर्थः। अत्र कस्यापि प्रश्नः अस्ति? महोदय, वदतु महोदय, कृष्णमहोदय। वृक्षपतितः इत्यपि समासः भवति वा महोदय? वृक्षात् पतितः वृक्षपतितः इत्यपि अस्ति। तत्र अपादानकारकत्वात् पञ्चमी तत्पुरुषः भवति वा न? पञ्चमी तत्पुरुषः भवति। तत् बहु विरलतया भवति इति कारणे अत्र सूच्यां न दत्तमस्ति। संस्कृतभारत्याः समासः इति पुस्तके भवन्तः पठितुं शक्नुवन्ति विस्तरेण। पत्रालये संस्कृतेपि तदस्ति, अस्ति सः समासः। अस्तु। अत्र तत्पुरुषेषु पाठः बहु व्यापकः अस्ति इति कारणेन प्रमुखसमासाः दत्ताः सन्ति। तदपि अस्ति तत्पुरुषसमासः। यत् भवन्तः पत्रालये संस्कृते प्रायः सर्वे पठितवन्तः तान् भेदान् अस्ति। अन्यः कोऽपि प्रश्नः? महोदय, नमस्कारः महोदय। वदतु। अत्र यः भीतिं प्राप्तवान् सः कर्ता, भीतः इत्युक्ते कर्ता इति उक्तवान् खलु महोदय? अध्यापकभीतः, वृष्टेः भीतः इत्युक्ते सम्यक् आगच्छति वा महोदय? अत्र भीतः वा भीतिः द्वयमपि भवति। उदाहरणार्थं चोरात् भयं चोरभयं, चोरात् भीतिः चोरभीतिः, चोरभीतः इत्यपि त्रीणि अपि पदानि, अथवा चोरभीः इत्यपि भवति। अर्थे कः भेदः इत्युक्ते भयं, भीतिः, भीः त्रयमपि समानं। भीतः इत्युक्ते यः भीतिं प्राप्तवान् सः इत्यर्थः। तदेव वृष्टिकारणेन यत् भयमस्ति तद् वृष्टिभयं, वृष्टिभीतिः, वृष्टिभीः इति वक्तुं शक्नुमः। भयम् इत्युक्ते
इदानीं भयं प्राप्तवान् मनुष्यः इति वक्तव्यं चेत् वृष्टिभयम् इति न वक्तव्यं, वृष्टिभीतः, वृष्टिकारणेन यः भयं प्राप्तवान् सः भवति वृष्टिभीतः इति वक्तव्यं। अत्र तु हेतुः वदतु, भवत्याः प्रश्नः कः? हेतुः वृष्टिः खलु महोदय? कारणं तु स्थानद्वयेपि हेतुः वृष्टिः एव। अहं भयं भीतिः इति विषये वदन् अस्मि, भवती वृष्टिविषये अवधानं करोति। भवत्याः प्रश्नं न अवगतवान् अहं पुनः। महोदय वृष्टिभीतः पुरुषः इति वाक्यं महोदय तदेव शक्यते इत्येव वदन् अस्मि अहं। ధన్యవాదం మहोदय. ముందర పదము ఏదైనా అవ్వచ్చు, రెండవ పదంలో భయము భీతి బిహి మూడు సమానార్థకాలు. భీత అనేటువంటిది భయము చెందిన వ్యక్తి అనేటువంటి విషయాన్ని నేను చెప్తున్నాను. మళ్ళీ వృష్టికి దానికి సంబంధం ఎందుకు పెడుతున్నాను నాకు అర్థం కాదు. పునః వదన్నస్మి, భయం భీతి భీహి ఏతాని త్రీణి अपि समानपदानि. तत्र पूर्वपदं हेतुः भवत्येव, तद् चोरस्यापि भवितुमर्हति व्याघ्रस्यापि भवितुमर्हति. भीतः इति पदस्य अर्थः भिन्नः, तद् वदन्नस्मि. पूर्वपदं सर्वदा हेतुः कारणमेव भवति, किन्तु यदि भयं प्राप्तवान् कर्ता इति वक्तव्यं चेत् चोरभयम् इति न वक्तव्यं, चोरभीतः इति वक्तव्यम् इति अहं वदन्नस्मि. वैष्णवी भगिनी अवगतवती वा? आं महोदय, धन्यवादः. प्रयोगः कर्ता इति वक्तव्यं चेत् भीतः इति वक्तव्यं. केवलं भयं चेत् भयपडटमु भयमु इत्यर्थः वक्तव्यं चेत् भयं भीतिः भीः त्रीणि अपि पदानि प्रयोक्तुं शक्नुमः. सः भेदः अस्ति द्वयोः मध्ये इति अहं वदामि. पूर्वपदं कारणं सर्वत्र चतुर्षु उदाहरणेषु अपि कारणमेव भवति. अन्यः कोऽपि प्रश्नः अस्ति कस्यापि? फस्ट् क्लियर् समीचीनतया अवगम्यते महोदय. प्रथमं कर्ता इति उक्तवान् खलु महोदय, तत्र किञ्चित् क्लेशम् अनुभवामि, अतः पृच्छन् अस्मि. इदानीम् अवगतवती वा न वा पुनः? अवगतवती महोदय, धन्यवादः. భయపడిన వాడు కర్త, భయము భావవాచకం. కర్త అని చెప్పాలంటే భీతి అని చెప్పడం తప్పు, భీతః అనాలి. భయము అనే అర్థంలో ఈ మూడు శబ్దాలు చెప్పొచ్చు. నేను క్లియర్గా చెప్పాను, ముందర చెప్పాను, ఇప్పుడు అదే చెప్తున్నాను. भवतु. षष्ठी तत्पुरुष समासं गच्छामः. पूर्वपदं षष्ठी विभक्तौ भवति, उत्तरपदं प्रथमा विभक्तौ भवति, किन्तु पूर्वपदं सम्बन्धं बोधयेत्. कस्य अस्य च कः सम्बन्धः भवेत्. यथा पुत्रः, कस्य इति प्रश्नः, तस्य उत्तरमिदं कस्य अथवा कस्याः. कस्य पुत्रः? पाण्डोः पुत्रः, पाण्डुपुत्रः. अथवा कस्याः पुत्रः इति प्रष्टुं शक्नुमः, कुन्तीपुत्रः इति वक्तुं शक्नुमः. तर्हि सम्बन्धार्थे षष्ठी तत्पुरुष समासः भवति. पतिः, कासां पतिः? प्रजानां पतिः. कस्याः पतिः? सीतायाः पतिः. इत्यादिषु अर्थेषु कस्य, कयोः, केषां, कस्याः, कयोः, केषाम् इति प्रश्नं पूर्वपदेन षष्ठी विभक्तौ यदि उत्तरं भवति, उत्तरपदं प्रथमान्तं भवति, तर्हि तत्र समासः भवति. स्वर्गस्य द्वारं, द्वारमस्ति. कस्य द्वारं? गृहस्य द्वारं, गृहद्वारं. मन्दिरस्य द्वारं, मन्दिरद्वारं. स्वर्गस्य द्वारं, स्वर्गद्वारम् इति क्रमशः भवति. एवं मृगाणां राजा. केषां राजा? मृगाणां राजा, पशूनां राजा. एवं पूर्वपदं सम्बन्धं कस्य, कयोः, केषां, कस्याः, कयोः, केषाम् इति उत्तरं पूर्वपदे यदि षष्ट्यन्तमस्ति, उत्तरपदं प्रथमान्तं भवति, तर्हि तत्र समासः भवति. सः समासः षष्ठी तत्पुरुषसमासः. सम्बन्धसामान्ये एषः समासः भवति इति तात्पर्यम्. अत्र कस्यापि प्रश्नः अस्ति? महोदय, षष्ठी विभक्त्यान्तं पदं शुभन्तेन समस्यते इति अस्ति. तत्र
अन्येषु भक्त्यान्तेषु सुबन्तेनैव समस्यन्ते खलु सत्यं सत्यं। तर्हि पुनः किमर्थमिति अत्र प्रश्नः। हा वस्तुतः प्रत्येकं समासः सुबन्तेन भवति, अतः वारं वारं लेखनीयमस्ति। नियमः अस्माभिः स्मर्तव्यः, अतः तत् पुनः पुनः वारं वारं कथ्यते। कदाचित् तिङन्तेन भवितुम् अर्हति वा इति सन्देहः न भवेत् इति स्पष्टार्थं सुबन्तेन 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 इति पदं भवति। क्वचित् शब्दैः इति अस्ति, पञ्चमी तत्पुरुषः सप्तमी तत्पुरुषः, अनयोः द्वयोः मध्ये भेदं पश्यतु। तत्र सर्वेषां सुबन्तानां समासः नास्ति, केवलं भय भीति भीता भीः तेषु शब्देषु एव समासः। सप्तम्यां पश्यन्तु, पंडित कुशल निपुण प्रवीण शब्दाः यदि पूर्वपदे उत्तरपदे भवन्ति तदानीमेव समासः, सर्वत्र सुबन्तशब्देन सह नास्ति इति भेदः अवगच्छति। आम् उत्तरपदं तु समासे अवश्यं सुबन्तं भवेदेव, तिङन्तेन सह समासः नास्ति। किन्तु अत्र व्यापकता अस्ति। षष्ठी तत्पुरुषः सर्वेणापि शब्देनापि भवितुमर्हन्ति सुबन्तशब्देन। सप्तमी तत्पुरुषः, तृतीया तत्पुरुषः, तृतीया नास्ति द्वितीया तत्पुरुषः, षष्ठी चतुर्थी तत्पुरुषः, सप्तमी तत्पुरुषः नियमित निश्चित शब्देषु एव भवति। यदा पञ्चम्यां भवन्तः पश्यन्तु, भयं भीति भीति भी एतैः शब्दैः सह एव समासः। अर्थ बलि हित शब्दैः एव समासः। अनन्तरं पूर्वसदृश इति शब्दाः एव, किन्तु षष्ठी सर्वैः शब्दैः सह भवति। द्वितीया तृतीया चतुर्थी पञ्चमी सप्तम्यामपि ते शब्दाः सुबन्तत्वेन भवन्ति चेदेव समासः। बिभेति इति क्रियापदं स्वीकुर्मः चेत् पुनः पञ्चमी तत्पुरुषः न भवति। चोरात् बिभेति इत्यत्र समासः नास्ति। चोरभीतः इति भवितुमर्हति, चोरभयं भवितुमर्हति, चोरात् बिभेति इत्यत्र समासः भवितुं नार्हति। कारणम् उत्तरपदं सुबन्तं नास्ति, तिङन्तमस्ति। धन्यवादः। एतत् सुबन्तेन इति समासः सर्वत्र आगच्छति, स्पष्टार्थम् इति अर्थः स्वीकरणीयः। पुनः पुनः किमर्थं वदति अस्माकं शिरोवेदना इति न चिन्तनीयं, स्पष्टतानिमित्तं वदति। षष्ठी विभक्त्यान्तं पदं सर्वैः सुबन्तैः समस्यते इति। सत्यम्। अत्र व्यापकता अधिका अस्ति, किन्तु द्वितीया तृतीया चतुर्थी पञ्चमी सप्तमीषु निश्चितशब्दैः सह एव समासः इति भेदः। आम् धन्यवादः। किन्तु पुनः वदन्नस्मि, वारं वारं सीताराम महोदय अपि वदति इति न चिन्तयन्तु। उत्तरपदं యద్యపి నిశ్చిత శబ్ద పండిత కుశల నిపుణ శబ్దాలతో మాత్రమే జరుగుతున్నా కూడా అవి సుబంతాలు అయినప్పుడు మాత్రమే సమాసాన్ని పొందుతాయి. బిభేతి అనేటువంటి క్రియాపదంలో కూడా భీ ఉంది కాబట్టి అక్కడ సమాసం చేస్తామంటే తింగంతాలతో పాటు సమాసాలు జరగవు ఇది అర్థः. షష్ఠీ తత్పురుష సమాసే కోపి ప్రశ్నः अस्ति कस्यापि? इदानीं सप्तमी तत्पुरुष समासं पश्यामः एकवारं. सप्तमी विभक्त्यन्तं पदं नाम पूर्वपदं क्षेत्रं वदति, कस्मिन् इति स्थानं वदति. उत्तरपदं निश्चितशब्दाः सन्ति, पंडितः, कुशलः, నిపుణः, ప్రవీణः. ఇటువంటి శబ్దాలు ఏవైనా కూడా, ఈ శబ్దాలే కాదు, ఇటువంటి శబ్దాలు ఏవైతే ఉన్నాయో వాటితో పాటు సమాసాన్ని పొందుతుంది సప్తమి. నామ కుశలः अस्ति सः, నేర్పరి. కస్మిన్ ధనుర్విద్యాయాం కుశలः, శాస్త్రేషు కుశలः, పురుషేషు కుశలः अस्ति, వేణువాదనే కుశలः अस्ति, कुरुषु कुशलः अस्ति, कुरु वंशे श्रेष्ठः अस्ति, कुशलः अस्ति. एवं कस्मिन् क्षेत्रे सः कुशलः, केषु सः पंडितः, कस्मिन् शास्त्रे अथवा केषु వేరిలో అతను గొప్పవాడు పండితుడు इति अर्थं यत्र वयं वदामः. पूर्वपदं सप्तम्यामस्ति, उत्तरपदं पंडितः, कुशलः, प्रमुखः, निपुणः, प्रवीणः, पटुः. पटुः इत्यपि तादृशः अर्थः अस्ति. शब्दः भवति चेत् सप्तमी तत्पुरुषसमासः भवति.
अत्र प्रवीण आदिशब्दाः इति सन्ति एकं वाक्यमस्ति पश्यन्तु आदि इत्युक्ते इटुवन्टि शब्दमुलु मोदलगु शब्दमुलु इत्यर्थः तर्हि पटुः प्रमुखः निष्णातः इत्यादयः शब्दाः अपि अत्र स्वीकर्तुं शक्याः किन्तु सर्वेपि शब्दाः न इति नियमः अस्ति अत्र उदाहरणानि पश्यन्तु धनुर्विद्यायां कुशलः धनुर्विद्यायां पंडितः धनुर्विद्यायां निपुणः निष्णातः प्रमुखः प्रख्यातः इत्यादि शब्दाः योजयितुं शक्याः तत्र सप्तमी तत्पुरुषसमासः भवति अत्रापि प्रश्नः कस्मिन् अथवा कस्यां कुशलः केषु पंडितः इति प्रश्नः सप्तम्यां तस्मिन् क्षेत्रे यदि सः निपुणः कुशलः अस्ति तत्र सप्तमी तत्पुरुषसमासः धनुर्विद्यायां कुशलः धनुर्विद्या कुशलः वेणुवादने निपुणः वेणुवादनिपुणः शास्त्रेषु पंडितः शास्त्रपण्डितः कुरुषु कौरवाः भवन्ति तेषु प्रथमा विभक्ति भवति कुरुः कुरुषु श्रेष्ठः कुरुश्रेष्ठः पुरुषेषु उत्तमः पुरुषोत्तमः पुरुषोत्तमः इत्यस्य विग्रहवाक्यं पुरुषोत्तमः इति वक्तव्यं नाट्ये प्रवीणः नाट्यप्रवीणः एवमेव प्रख्यातः प्रसिद्धः पटुः निष्णातः इत्यादि पदानि वयं योजयितुं शक्नुमः अत्र कस्यापि सन्देहः अस्ति महोदय सप्तमी तत्पुरुषसमासे पूर्वपदं सप्तमी विभक्त्यन्तम् अस्ति वा महोदय सत्यं उत्तरपदं तस्मिन् कः प्रश्नावाचकं भवति प्रश्नवाचकं कः नाम कः कुशलः निपुणः कः प्रख्यातः महोदय इत्यादयः शब्दाः इటువంటి शब्दाः प्रसिद्धः पंडितः निपुणः निष्णातः इत्यादि पदानि भवन्ति महोदय धन्यवादः महोदय अन्यः कोऽपि प्रश्नः अस्ति మహోదయ విషయ సప్తమి మాత్రమే వస్తుందా మహోదయ అంటే ఇప్పుడు గృహస్థితः అనే మాట రాదా गृह अस्ति भवति खलु इदानीं पुरुषः विषयसप्तमी नास्ति पुरुषेषु उत्तमः इत्यत्र पुरुषः विषयसप्तमी वा नाट्यं స్థలం भवति भवति अवश्यं तत्रापि भवति तत्रापि किन्तु उत्तरपदम् एतदेव भवेत् पंडितः कुशलः निपुणः इदानीं शूरशब्दः अस्ति यः पुरुषः युद्धे शूरः भवति युद्धशूरः इति वक्तुं शक्नुमः केचन पुरुषाः भवन्ति गृहे एव शूराः भवन्ति गेहे शूराः इति शब्दः अस्ति गृहे शूरः सः गृहशूरः इत्यादि प्रयोगाः सन्ति भवति तत्र सन्देहः नास्ति अस्तु महोदय किन्तु उत्तरपदम् एतादृशशब्दः भवेत् पंडितः शूलः निपुणः एतादृशशब्दः अन्यः कोऽपि प्रश्नः कस्यापि अस्तु इदानीम् अत्र यानि पदानि भवन्तः दृष्टवन्तः प्रथमा आरभ्य सप्तमी पर्यन्तं भवतां कृते किञ्चित् कार्यम् अद्यारभ्य दिनद्वयं दिनत्रयं समयं स्वीकुर्वन्तु समानपदानि स्वीकृत्य नाम उत्तरपदम् अथवा तत् समानार्थकपदं स्वीकृत्य नूतनपदानां रचनार्थं प्रयत्नः करणीयः यथा उक्तवान् खलु धनुर्विद्यायां निपुणः इति स्थाने धनुर्विद्याशब्दं निष्कासयन्तु वेणुवादं निष्कासयन्तु अन्यं नूतनं पदम् एकं योजयित्वा तादृशसमासपदानि निर्मातुं भवन्तः प्रयत्नं कुर्युः तेनैव समासस्य अध्ययनस्य प्रयोजनमस्ति केवलं विद्यमानपदस्य समासनाम कथनम् एकस्तरः प्रथमस्तरः इतः परं किं करणीयं नियमं ज्ञातवन्तः तादृश उदाहरणानि अस्माभिः सङ्ग्रहणीयानि सन्ति यथा उदाहरणं पश्यन्तु गुणातीतः एतत् पदं तत्र अभ्यासेषु नास्ति गुणाः के सन्ति अस्माकं कामक्रोधादयः दुर्गुणाः सन्ति
काम क्रोध लोभ इत्यादि अरिषड्वर्गाः इति वयं वदामः। तेपि गुणाः सन्ति मनुष्यस्य। तेभ्यः गुणेभ्यः अतीतः अस्ति कश्चन। तान् గుణములను అతిక్రమించినవాడు, అంటే ఎటువంటి గుణాలను లేనివాడు, లేదు గుణములకు లోబడినవాడు ఇత్యర్థः। गुणातीतः इति शब्दः अस्ति। तत्र कः समासः अस्ति? गुणान् अतीतः गुणातीतः। अत्र अतीतशब्दः अस्ति द्वितीया तत्पुरुषसमासस्य एकम् उदाहरणम्। अतः द्वितीया तत्पुरुषसमासः इति अस्ति। अग्रे योगम् आरूढः कः समासः अस्ति? द्वितीया तत्पुरुष तत्पुरुषसमासः। स्वर्गं गतः द्वितीया गतः इति शब्दः अस्ति। सत्यं, गतः इति भवति द्वितीया। कामान् कामी, कामकामी इति भवतु। अत्र कामान् कामी इति अस्ति, न कामकामी इति। सर्वं गतः नन्दी, सर्वं गतः सर्वगतः। अत्र 1 2 3 अत्र लिखितं तद् विग्रहवाक्यम्। अनन्तरं समस्तपदम् अस्माभिः लेखनीयम्। अत्र तृतीयस्य उदाहरणस्य कामान् कामी इत्यत्र न कामकामी, కామములంటే కోరికలను కోరుకునేవాడు ఇత్యర్థే ద్వితీయ తత్పురుష సమాసः अस्ति। कामकामी इति लेखनीयं। कामान् कामी इति टङ्कणदोषः अस्ति। एतत् किञ्चित् करेक्ट् कुर्वन्तु भवन्तः। आं महोदय, अहं श्लोकमपि दृष्टवती महोदय। कामकामी इति भवति पदम्। आं महोदय, कामकामी अस्ति महोदय। आं धन्यवादः। लेखनं द्वितीय तत्पुरुष समासः। अग्रे विधिना दृष्टः, विधि दृष्टः तृतीया तत्पुरुष। तृतीय तत्पुरुष। महोदय विधिना दृष्टः अर्थः कः? विधि इत्युक्ते ब्रह्म अथवा मन तलरात इत्यर्थं। भाग्यमिति वयं वदामः खलु तेलुगुभाषायां। तेन सः दृष्टः अस्ति, नाम आशीर्वादं प्राप्तवान् इत्यर्थे सः भावः अस्ति। विधिना ब्रह्मणा अथवा भाग्येन दृष्टः नाम आशीर्वादं प्राप्तवान् इत्यर्थे सः समासः। विधिशब्दस्य सः अर्थः अपि अस्ति। विधाता, धाता, विधिः एते सर्वेपि ब्रह्मशब्दमपि ब्रह्म भाग्यमित्यपि अर्थं वदतः। अस्तु, अत्र विधिना इति कर्तरि तृतीया वा कर्मणि तृतीया, करणे तृतीया वा? कर्मणि कर्मणि नास्ति खलु। कर्मणि प्रयोगं त्यजन्तु। विधिना इत्यत्र तृतीया विभक्तिः कर्तारं सूचयति वा करणं सूचयति वा? साधनं वा कर्ता वा? कर्ता। कर्ता। बुद्ध्या युक्तः, बुद्धियुक्तः तृतीया तत्पुरुष। तृतीया तत्पुरुष समासः। भक्त्या उपहृतं, भक्त्युपहृतं तृतीया तत्पुरुष। भक्त्युपहृतं, सम्यक्। भक्त्या उपहृतं, भक्त्युपहृतम् इति कः समासः? तृतीया तत्पुरुष समासः। तृतीया तत्पुरुष। मन्त्रैः मन्त्रहीनं तृतीया तत्पुरुष। पुनः अहं वदन्नस्मि, कृपया नूतनतनस्य ये जनाः सन्ति ते शृण्वन्तु। प्राचीनाः ये सन्ति ते वदन्तु। परीक्षाम् इदानीम् अग्रिममासे प्राचीनाः लिखन्ति, नूतनानाम् उत्साहः अस्ति, अहम् अङ्गीकरोमि। सः उत्साहः अग्रिमगणे भवन्तः दर्शयन्तु, अत्र मास्तु। यतः भवताम् उत्साहेन ये परीक्षां लेखिष्यन्ति ते सर्वे पृष्ठतः न गच्छन्ति इति निवेदनमस्ति। पुनः कस्यापि मैक् आन् अस्ति, पश्यन्तु सर्वेपि। कस्यापि मैक् आन् अस्ति? वेदल सत्यनारायण महोदय, सत्यनारायण महोदय कृपया म्यूट् करोतु, बहु ध्वनिः आगच्छति। धन्यवादः, धन्यवादः।
उदाहरणानि वयं समापितवन्तः। अष्टमम् उदाहरणं सत्यनारायणमहोदय गतवानेव अस्ति। अस्तु महोदय एकं संशयं महोदय। वदतु। महोदय अत्र सर्वं गतः इत्यत्र समासम् अवगम्यते, परन्तु अर्थः सर्वव्यापी इति अस्ति महोदय, कथं महोदय? हा, तदेव वक्तुं शक्नुमः। सर्वस्थानानि यः भ्रमणं कृतवान्, सर्वान्, अत्र गमधातोः ज्ञानम् इत्यपि अर्थः अस्ति, सर्वत्र व्यापृतः इत्यर्थः अपि अस्ति। यथा देवः सर्वगतः अस्ति, अन्निंटिलो व्यापिंचिनवाडु इत्यपि अर्थः अस्ति। సందర్భానుసారం అర్థः స్వీకరణీయः భవతి। అన్ని పోయినవాడని కూడా అర్థం వస్తుందా మహోదయ? అన్ని తిరిగినవాడు, అన్ని చోట్లకి వెళ్ళినవాడు ఇత్యపి అర్థः భవతి। అన్నింటినీ పోగొట్టుకున్నవాడని వస్తుందా? నా నా కాదా? कुत्र अस्ति? गमधातोः गमनम् इत्यर्थः अस्ति, ज्ञानम् इत्यर्थः अस्ति। ధన్యవాదాలు. పోగొట్టుకున్నవాడు ఇత్యర్థः नास्ति तत्र। अस्तु। अग्रे। सम्यक्। श्रद्धा विरहितं, श्रद्धया विरहितं, श्रद्धा विरहितं, कः समासः? తృతీయా తత్పురుష. తృతీయ తత్పురుష సమాసः। सम्यक्। श्रद्ध लेनटुवन्टिदि इत्यर्थः। तेलुगु भाषायां श्रद्धया इति तृतीया विभक्ति प्रयोगः न भवति। श्रद्ध लेनटुवन्टिदि इति प्रयोगः तेलुगु भाषायाम् अनुवादं कुर्मः चेत् श्रद्धा विरहितम् అంటే श्रद्ध लेकुंडा చేసిన పని। तत्र तृतीया विभक्तेः प्रत्ययः न दृश्यते, किन्तु तत्र समासः अस्ति तृतीया तत्पुरुष समासः। यत् तृतीया तत्पुरुष समास पाठनसमये अहं द्वित्रिवारम् उक्तवान्, अनुवादः सर्वत्र उचितः न भवति। एतादृश सन्दर्भेषु समासेषु क्वचित् भिन्ना एव विभक्तिः भवति। अस्तु, यथा भाववाचकशब्देषु तृतीया भवति इति वयं पठितवन्तः। तृतीया विभक्ति प्रयोगसन्दर्भे एषः भाववाचकः शब्दः, श्रद्धा भक्तिः एवं। किन्तु भक्त्या उपहृतम् इत्युक्ते भक्तितो तेच्चिनटुवन्टिदि इति तृतीया श्रूयते। श्रद्ध लेनटुवन्टिदि इत्यत्र श्रद्ध चेत लेनटुवन्टिदि इति तेलुगु भाषायाम् अनुवादः न भवति, अन्यः एव अनुवादः भवति। एषः भेदः। अस्तु, गुणैः अन्वितं, गुणान्वितं, गुणान्वितं महोदय, गुणान्वितं। తృతీయ తత్పురుష. अर्थः महोदय? గుణముల చేత కూడినటువంటి వ్యక్తి। గుణాన్వితం ఈశ్వరం ద్వితీయ విభక్తి అస్తి తత్ర। గుణైః అన్వితః, గుణముల చేత ఉన్నవాడు ఇత్యర్థः। अन्वित शब्दस्य अर्थः युक्तः इत्यर्थः। दम्भाय इदं, किं भवति अत्र समासपदं? చతుర్థి. महोदय दम्भार्थम् इति भवति। दर्पमु कोसम् इत्यर्थः तेलुगु भाषायाम्। एषः बहु कार्यं वदति, कार्यं करोति। किमर्थम् इत्युक्ते लोके तस्य प्रसिद्धिः भवति। दर्पं तन गोप्पदनानि चूपिंचडं कोसमु इत्यर्थे दम्भार्थं तत् करोति इत्यर्थः। मह्यम् इदं మదర్థం. चतुर्थी तत्पुरुष। अवहासाय इदं, अवहासार्थं, सम्यक्, चतुर्थी तत्पुरुष समासः। अग्रे योगात् भ्रष्टः, योगभ्रष्टः. पंचमी तत्पुरुष समासः। अहं उक्तवान् खलु, प्रमुखसमासाः अत्र दत्ताः सन्ति। यथा भयं भीतिः इति समासः एव तत्र दत्तः अस्ति, किन्तु योगभ्रष्टः, वृक्षपतितः इत्यादीनि उदाहरणानि अत्र न दत्तानि सन्ति, किन्तु तत्रापि समासः भवत्येव इति अस्माभिः स्मर्तव्यम्। भ्रष्टः आगच्छति चेदपि वयं पञ्चमे स्वीकरणीयं खलु महोदय? पूर्वपदं किम्? योग पञ्चमे अस्ति। पञ्चमे अस्ति। कर्मणा भ्रष्टः तृतीयापि अस्ति। कर्मद्वारा भ्रष्टः, आचारमुद्वारा इति तृतीया अस्ति। कर्म तत्र कारणमस्ति, तदपि अस्ति प्रयोगः। योगमुल नुंडि तन योगमुल वलन कारणमु चेत हेतुवु योगभ्रष्टः, कार्यमुल चेत तृतीया तत्रापि अस्ति। भ्रष्टशब्दः भवति चेत् पञ्चमी इति न स्वीकरणीयः। धन्यवादः।
अमृतात् महोदय वदतु वदतु పతిత శబ్దం పంచమి కూడా వాడుకోవచ్చు కదా तदेव उक्तं खलु అంటే పతిత అన్నది ఇక్కడ ద్వితీయ మాత్రమే చెప్పారు कुत्र స్విత అతీత పతిత గత ప్రాప్త भावाः भिन्नाः सन्ति अहम् उक्तं खलु पतितः इत्युक्ते अन्दिलो इत्यर्थे दानि नुण्डि इत्युक्ते पञ्चमी तत्पुरुषसमासः भवति किन्तु अत्र पतितशब्दः कस्मिन् अर्थे अस्ति भवती एकवारं पश्यतु कूपे पतितः कूपमु यन्दु पडिनवाडु इत्यर्थे कूपं कर्मपदं भवति तत्र द्वितीयः तत्पुरुषः भवती पञ्चमी यद् वदति नुण्डि इत्यर्थे अर्थः भिन्नः अस्ति पतितशब्दस्य प्रयोगे सप्तविभक्तयः अपि भवन्ति अर्थानुसारं द्वितीयः तत्पुरुषः वा पञ्चमी तत्पुरुषः वा इति ज्ञातव्यम् అర్థానుసారం సమాసः కరణీయः समासः अपि अर्थानुसारं भवति वाक्यप्रयोगः अर्थानुसारं भवति तदनुसारं विभक्तिः भवति भेदः अवगते कूपपतितः इत्यत्र कूपात् अन्यत्र पतितः इति न कूपमिति स्थानम् अथवा स्थाने यः पतितवान् इत्यर्थः अस्ति किन्तु वृक्षपतितः इत्यत्र वृक्षे पतितवान् इति नास्ति वृक्षस्थानात् पतितवान् इत्यर्थः अस्ति तत्र पञ्चमी कूपपतितः इत्यत्र द्वितीया द्वयोः मध्ये अर्थः महान् भिन्नः अस्ति तत्र द्वितीयः तत्पुरुषः कूपं पतितः इत्यर्थे भवति वृक्षात् पतितः इत्यत्र पञ्चमी तत्पुरुषः भवति एवं भेदः अस्ति ఇది నూతిలో పడినవాడు इति तेलुगु अनुवादः इति तेलुगु अनुवादः किन्तु नूतिलो इति पतनस्य आधारः अस्ति यद्यपि कूपं किन्तु तत्र कर्मपदत्वेन स्वीकरणीयं द्वितीयात् भवति विभक्तिः अस्तु अग्रे अमृतात् उद्भवः अमृतोद्भवः అమృతోద్భవః पञ्चमी तत्पुरुषः పంచమి తత్పురుష अत्र पाठे भीतिः इत्यत्र पञ्चमी तत्पुरुषः अस्ति किन्तु भ्रष्टः कृपया उत्तरदानानन्तरं मैक् म्यूट् कुर्वन्तु भवन्तः चलनचित्रं पश्यन्ति वा न जानामि दूरदर्शनस्य ध्वनिः महान् आगच्छति तेन मम कर्णस्य नाशः भवति अन्येषामपि कष्टमस्ति उत्तरम् उक्त्वा झटिति मैक् म्यूट् कुर्वन्तु इति निवेदनं प्रार्थना अस्ति एषा वस्तुतः दूरदर्शनं पश्यन्तः कथं पाठं शृण्वन्ति इति ममापि किञ्चित् बाधः अस्ति न्यूनातिन्यूनं पार्श्वप्रकोष्ठे आगन्तव्यम् अथवा दूरदर्शनं कर्तनं करणीयं स्थगनीयम् अत्र गीतानि अपि श्रूयन्ते किञ्चित् बाधा अस्ति मम अस्मिन् विषये अहं तु अन्यानि कार्याणि त्यक्त्वा पाठयन् अस्मि भवन्तः दूरदर्शनं पश्यन्ति बालैः सह क्रीडन्तः सन्ति एतत् सर्वं किञ्चित् मम बाधां जनयति अस्मिन् विषये अस्तु अग्रे चलामः कर्मणः అమృతముతో పుట్టిన అనేది ఇచ్చారు మహోదయ శ్లోకే అస్తి మహోదయ अमृतमु वलन अथवा अमृतमु नुण्डि इदानीम् अनुवादं न चिन्तयतु भवती तत्पुरुषसमासम् अवगतवती सर्वत्रापि अनुवादः न चिन्तनीयः यत्र अनुवादे भेदः अस्ति तदहं वदामि अमृतात् उद्भवः अमृतोद्भवः अमृतकारणेन उद्भवः इति हेत्वर्थेपि अथवा अमृतस्थानात् उद्भवः इत्यपि चिन्ता नास्ति कर्मणः అమృతం వలన అని కూడా అమృతం వలన పుట్టినవాడు అనేది కూడా सत्यं कर्मणः समुद्भवः वयं कर्म आचरामः तद्वारा पुण्यमपि आगच्छति पापमपि आगच्छति तद् कर्मणः समुद्भवः कर्म समुद्भवः स्वर्गं वा नरकं वा अस्माकं कथम् उद्भवति भवति इत्युक्ते कर्मकारणेन कर्मणः समुद्भवः पञ्चमी तत्पुरुषसमासः अस्ति अस्माकं यत् पुण्यकर्म पापकर्म अस्ति तस्मात् यत् फलम् उद्भवति तत् कर्म समुद्भवः तत् स्वर्गमपि भवितुमर्हति नरकमपि भवितुमर्हति इति भावः अत्र कर्मं वलन కలిగేటువంటి ఫలము పుట్టేటువంటిది ఇత్యర్థः अत्र न स्वीकरणीयः यत् भवति तत् मम स्क्रीन् दृश्यते खलु यदहं दर्शयामि आं महोदय अत्र मम मोबैल् मध्ये न दर्शयति अस्तु अग्रे चलामः षोडश
आचार्यस्य उपासनम् आचार्योपासनं मम भक्तिः चतुर्दश अस्ति महोदय कर्मणः समुद्भवः अभवत् खलु कर्म समुद्भवः उक्तवान् तदुक्त्वा एव अग्रे आगतम् कर्मणः कर्मद्वारा कर्मकारणात् यद् पुण्यं वा पापं वा स्वर्गं वा नरकं वा भवति तद् कर्म समुद्भवः इति उक्तवान् आचार्यस्य उपासनम् आचार्योपासनम् अग्रे मम भक्तः कथं भवति मद्भक्तः मद्भक्तः तथा मम इत्यस्य मूलपदं मत् मद्भक्तः एतत् नरलोकस्य वीराः नरलोकवीराः षष्ठी तत्पुरुष उत्तमम् आत्मनि रतिः आत्मरतिः सप्तमी सप्तमी पुरुष समासः युद्धे विशारदः युद्धविशारदः युद्धविशारदः एवम् अत्र एतावत्पर्यन्तं वयं सप्त तत्पुरुषाणां सामान्यनियमान् ज्ञातवन्तः तत्र कुत्र कुत्र कः समासः भवति कैः शब्दैः सह समासः भवति इति सामान्यनियमान् प्रसिद्धनियमान् पठितवन्तः क्वचित् अन्यनियमाः अपि सन्ति तेषां निमित्तं भवन्तः पत्रालये संस्कृतपुस्तकेपि पठितुं शक्नुवन्ति द्वितीयं समासः इति एकं पुस्तकम् अस्ति संस्कृतभारत्याः तदपि पश्यन्ति चेत् सर्वेपि नियमाः तत्र दत्ताः सन्ति लघु लघु एकमेव उदाहरणं लभ्यते तादृश उदाहरणानि अपि तत्र दत्तानि सन्ति तद्भवन्तः द्रष्टुं शक्नुवन्ति अग्रे कर्मधारय समासः एतत् आरम्भं कुर्मः कर्मधारय इति समासस्य नाम कदा भवति इत्युक्ते विशेषणविशेष्यभावः इति वयं वक्तुं शक्नुमः नाम विशेषणविशेषपदयोः यः समासः भवति सः समासः कर्मधारय समासः तर्हि विशेषणविशेषं कथं भवति इत्युक्ते पदद्वयमपि समानविभक्तौ भवति तद् विशेषणविशेष्यभावः इति वयं वदामः इति एकम् उदाहरणमपि वदामि समानार्थकत्वम् इत्यपि वक्तुं शक्नुमः अथवा किं वदामः सामानाधिकरण्यं क्षम्यतां समानार्थकत्वं नास्ति सामानाधिकरण्यम् अधिकरणं नाम किम् आधारः अधिकरणं ययोः शब्दयोः आधारः एकः एव अस्ति तत्र समानाधिकरण्यम् इति वयं वदामः तत्र विशेषणविशेषभावः भवति उदाहरणं वदामि सुधा श्वेतः सुधाखण्डः इति पदद्वयं पुनः वदन्नस्मि श्वेतः सुधाखण्डः महोदय मरొక్కసారి చెప్పరా ఇంత पुनः वदामि दशवारं वदामि अहं यद् वदन् अस्मि पदं शृण्वन्तु समस्या यत्र अस्ति तत्र अण्डर्लैन् कृत्वा पृच्छन्तु यतः अहं यद् वदन् अस्मि तत् फ्लो गच्छति चेत् पुनः आरम्भः करणीयः भवति समान आधिकरण्यं समानम् अधिकरणम् इत्यर्थः समानाधिकरण्यम् इति पदं पुनः वदन्नस्मि समानम् अधिकरणं समानाधिकरण्यम् अधिकरणं नाम किम् आधारः इत्यर्थः ययोः शब्दयोः ఏ రెండు శబ్దాలకు ఆధారము ఒక పదమే అవుతుందో तद् समानाधिकरणं तत् कदा भवति इत्युक्ते विशेषणस्य विशेष्यस्य श्वेतः सुधाखण्डः अथवा रक्तं पुष्पम् इति पदद्वयम् अत्र श्वेतः इत्यत्र का विभक्तिः अस्ति सुधाखण्डः इत्यत्र का विभक्तिः अस्ति विशेषणविशेषयोः प्रथमः नियमः समानविभक्तिः इदानीं द्वितीयः प्रश्नः श्वेतत्वं कुत्र अस्ति श्वेतः इति गुणः कुत्र अस्ति सुधाखण्डे अस्ति सुधाखण्डत्वं बालकत्वम् इति गुणः कुत्र अस्ति सुधाखण्डे एव भवति अतः श्वेतः इत्यत्र श्वेतत्वमपि सुधाखण्डे अस्ति सुधाखण्डः इत्यत्र सुधाखण्डत्वम् अपि सुधाखण्डे एव अस्ति इत्युक्ते पदद्वयस्यापि आधारः एकः एव रक्तं पुष्पं
पुष्पत्वं पुष्पमिति गुणः कुत्र अस्ति पुष्पे अस्ति रक्तमिति रक्तवर्णत्वं कुत्र अस्ति पुष्पे अस्ति पुष्पे एव अस्ति पुष्पे अस्ति यद्यपि पदद्वयं वाक्ये किन्तु द्वयोः अपि अर्थः समानः आधारः अर्थः न आधारः समानः तदेव समानाधिकरण्यं समान आधिकरण्यं पुनः सन्धिः अस्ति तत्र समानाधिकरण्यम् अधिकरणं द्वयोः समानमस्ति यथा उष्णोदकम् इति पदम् उष्णत्वं कुत्र अस्ति उदके अस्ति पृथक् उष्णत्वं पृथक् उदकत्वं द्रष्टुं वयं न शक्नुमः उदकम् उदके अस्ति नाम उष्णगुणः अपि उदके अस्ति उदकत्वमपि उदकशब्दे एव अस्ति एतदेव समानाधिकरण्यम् इति पदं तत्र विशेषणविशेषभावः भवति विशेषणविशेषभावयोः प्रथम समाना विभक्तिः भवति इत्यादीन् नियमान् वयं पूर्वमेव जानीमः इति कृत्वा तादृशशब्दयोः यः समासः भवति सः समासः अपि तत्पुरुषसमासः एव किन्तु तस्य नाम कर्मधारय समासः इति नाम उत्तरपदमेव प्रधानं भवति अत्रापि उदकमेव प्रधानं कीदृशम् उदकम् उष्णगुणयुक्तम् उदकम् उष्णगुणयुक्तम् उदकम् इत्यर्थः स्वीकरणीयः अतः उत्तरपदप्रधानः तत्पुरुषः तत्पुरुषस्य एकः भेदः अस्ति कर्मधारय समासः तर्हि कर्मधारय समासः विशेषणविशेषभावयोः भवति तत्र उपभेदाः अपि सन्ति तान् वयं क्रमशः पठामः एतानि वाक्यानि परिशीलयत भाण्डे नाम पात्रे उष्णोदकमस्ति किमस्ति उदकमस्ति कीदृशम् उदकं तद् उष्णम् उदकम् उष्णम् उदकम् उष्णोदकमस्ति मेघश्यामः श्रीकृष्णः सर्वेषां प्रियः अस्ति मेघश्यामः श्रीकृष्णः सर्वेषां प्रियः अस्ति कः प्रियः अस्ति श्रीकृष्णः प्रियः कीदृशः श्रीकृष्णः श्यामः नल्लनिवाडु सः कृष्णवर्णः श्यामवर्णः अपि बहुविधः अस्ति कीदृशः श्यामवर्णः मेघः इव मेघः अहं वदन्नस्मि प्रश्नं करोमि समयं ददामि तदा अवगच्छन्तु मेघः इव श्यामः यतः एतानि पदानि बहु मुख्यानि भवन्ति भवन्तः मध्ये स्वयं वदन्ति अन्ये श्रोतुं न शक्नुवन्ति तर्हि विषयं न अवगच्छन्ति उष्णम् उदकं मेघश्यामः अनयोः मध्ये भेदः अस्ति उष्णम् अस्ति उदकं वेडि नीडु किन्तु मेघश्यामः तथा नास्ति मेघः इव श्यामः मेघमूलवण्ट्ले नल्लनि कृष्णुडु इत्यर्थः श्यामः इति कृष्णस्य विशेषणं श्यामस्य उपमानं पोलिका मेघशब्देन सह मेघमूलवण्टि नल्लनि कृष्णुडु श्यामशब्दः विशेषणमस्य श्रीकृष्णस्य श्यामस्य उपमानमस्ति पोलिका अस्ति मेघशब्दः न तु मेघः विशेषणं विशेषणं किमस्ति श्यामशब्दः विशेषणं कृष्णस्य विशेषणम् अत्र मेघशब्दः साक्षात् विशेषणं नास्ति उपमानं सोपि कर्मधारय समासः सः भवति उपमान पूर्वपद कर्मधारय समासः इति वयं वदामः तदग्रे पठामः अग्रिमं वाक्यं पश्यन्तु चन्द्रशेखर आजादः देशाय प्राणान् अर्पितवान् चन्द्रशेखर आजादः प्राणान् दत्तवान् सः कीदृशः अस्ति सिंहसदृशः सिंहः अस्ति किन्तु केषु सिंहः मृगेषु सिंहः वा पशुषु सिंहः वा न कृपया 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 अहं वदामि पूर्णं शृण्वन्तु प्रश्नः नास्ति इदानीं मम पुरुषेषु सिंहः इव पुरुषలలో सिंहमु वंटि सिंहशब्दः अत्र विशेषणं नास्ति अपि च पोलिका उपमानम् उत्तरपदमस्ति सिंहमु वंटि वाडु పురుషులలో సింహము వంటి వాడు ముందరి ఉదాహరణలో మేఘము వలె నల్లని వాడు
ఇక్కడ పురుషులలో సింహము వంటి వాడు, అక్కడ ఉపమానం అంటాం మనం, పోలికని చెప్పేటువంటిది. చంద్రుని వంటి ముఖము, మేఘము లాంటి నల్లని వాడు, ఇవన్నీ పోలికలు చెప్పేటువంటి శబ్దాలు. అత్ర సింహ అపి పోలిక ఉపమానం బోధయతి. కేషు పురుషేషు సింహ ఇవ. అత్ర ఉపమాన उत्तरपद कर्मधारयः इति स्मरन्तु, कृपया लिखन्तु आवश्यकं లేదు. पुरुषेषु सिंहः इव यः अस्ति चन्द्रशेखर आजारः सः देशाय प्राणान् अर्पितवान् अस्ति इति पदे पुरुषसिंहः इत्यत्रापि कर्मधारयसमासः अस्ति, किन्तु उपमान उत्तरपदकर्मधारयः इति एतस्य नाम। जागरूकतया पश्यन्तु। पुरुषेषु सिंहः इव। पूर्वपदे कथं विग्रहवाक्यं? मेघः इव श्यामः। మేఘము వంటిలే నల్లనివాడు, పురుషులలో సింహము వంటివాడు అనయోహ మధ్య అర్థభేద. మేఘశ్యామ ఇది ఉపమాన పూర్వపద కర్మధారయ. మేఘము ఉపమానం, అది పూర్వపదంలో ఉంది కాబట్టి ఉపమాన పూర్వపద కర్మధారయ. పురుషేషు సింహ ఇవ ఉపమాన उत्तरपद कर्मधारय इति द्वयोः मध्ये भेदः अवगन्तव्यः। सम्यक्? अत्र अनयोः मध्ये भेदम् अवगतवन्तः? चतुर्थम् उदाहरणं पश्यन्तु। विद्याधनं सर्वधनप्रधानम् इति वाक्यं प्रसिद्धमस्ति। किं सर्वधनप्रधानं, किं विद्याधनं, किं तद् धनं धनमस्ति वा? अत्र धनम् इत्युक्ते व्यवहारनिमित्तं यत् साधनं भवति तद् धनं। विद्या एव धनं, विद्यये धनमु इत्यर्थे किं वदामः, एतस्य समासस्य नाम कोऽपि वक्तुं शक्नोति? अवधारणपूर्वपद कर्मधारे समासः। विद्या एव धनं, विद्याधनं, विद्यये धनमु, तद् वसुधधनं नास्ति, किन्तु अन्यविधं धनं तस्य समीपं नास्ति। धनम् इत्युक्ते अष्टविधधनानि सम्पत्तयः सन्ति। धान्यं, धनं, लोहः, गो, एते सर्वे धनस्य पर्यायशब्दः प्राचीनकाले, यद्द्वारा वयं धनस्य क्रयणं विक्रयणं कर्तुं शक्नुमः साक्षात्। विद्याधनेन धनस्य क्रयणं विक्रयणं न भवति। उदाहरणार्थं गावः सन्ति, प्राचीनकाले 10 गावः दीयन्ते, स्थलं क्रीणन्ति। एवं धान्यं दत्वा लोहं क्रीणन्ति, लोहं दत्वा अन्यत् किञ्चित् स्वीकुर्वन्ति। तद् विनिमयस्य साधनमस्ति धनम् इत्युक्ते। किन्तु विद्या एवं दत्वा पुनः स्वीकर्तुं न शक्यते। तथा विद्या एव, विद्यये धनम्, अन्यविधधनं तस्य समीपे नास्ति इति भावः। अवधारणपूर्वपदकर्मधारयः इति तस्य नाम अस्ति। विद्याधनं सर्वधनप्रधानं। हिमालयपर्वतः भारतस्य उत्तरभागे विराजते। अत्र पर्वतः अस्ति, हिमालयः इति पर्वतः इति समासः। अत्र विग्रहवाक्यं कथं वक्तव्यं? हिमालयमु अनेटुवंटि पर्वतमु, आरावली पर्वताः इति वयं वदामः। आरावली इति नामक पर्वताः इत्यर्थः। तत्र एतस्य समासस्य नाम कोऽपि वक्तुं शक्नोति? संभावना पूर्वपद कर्मधारे समासः इति। कर्मधारस्य अत्र 5 प्रकाराः दत्ताः सन्ति। विग्रहवाक्यं पश्यन्तु। एतेषु वाक्येषु स्थूलाक्षरैः मुद्रितानां समस्तपदानां विग्रहवाक्यं भवति। उष्णम्, उदकम्, उष्णोदकम्, एतत् साक्षात् विशेषणविशेषभावः। कर्मधारये 90% 90% శబ్దాలు ఇవే ఉంటాయి, మిగిలిన 10% ఈ 4 రకాలు ఉంటాయి అనయో మధ్య భేదः। ఉష్ణోదకం సాక్షాత్ విశేషణవిశేషభావः कर्मधारयः। मेघः इव श्यामः, तत्सर्वं मैकानस्य एकवारं पश्यन्तु सर्वेपि। मेघः इव श्यामः, मेघमु वले नल्लनिवाडु। पुरुषः सिंहः इव, पुरुषः सः किन्तु सिंह इव, पुरुषुలలో సింహము వంటి వాడు ఇత్యర్థ। పురుషः एव सिंहः, పురుషుడే కానీ సింహము వంటి పురుషుడు। सिंहशब्दः अत्र उपमानं, कस्य? पुरुषस्य उपमानं। सः पुरुषः कस्य विशेषणं?
चन्द्रशेखरस्य विशेषणं विद्या एव धनं विद्याधनं हिमालयः इति पर्वतः हिमालयपर्वतः ఈ 4 ఉదాహరణలు కర్మధారయలో 10% ఉదాహరణలే మనకి దొరుకుతాయి. కానీ కర్మధారయ సమాసంలో ఎక్కువ ఉదాహరణలు దొరికేవి విశేషణ విశేష భావానికి సంబంధించిన కర్మధారయ ఉదాహరణలే 90%. ఏతాని సర్వాణి అపి కర్మధారయ సమాసస్య ఉదాహరణాని. కర్మధారయ సమాసः తత్పురుష సమాసస్య భేదः कर्मधारय समासे पूर्वपदम् उत्तरपदं चापि समान विभक्त्यन्तं भवति. तत् प्रथमा विभक्त्यन्तं भवति. उष्णम् उदकं, मेघः श्यामः, पुरुषः सिंहः, विद्या धनं, हिमालयः पर्वतः इति पदद्वयमपि प्रथमा विभक्तौ भवति इति एतावत्पर्यन्तं वयं पठितवन्तः. कर्मधारय समासस्य भेदाः विशेषण पूर्वपदकर्मधारयः, उपमान पूर्वपदकर्मधारयः, उपमान उत्तरपदकर्मधारयः, अवधारणा पूर्वपदकर्मधारयः, संभावना पूर्वपदकर्मधारयः इति प्रसिद्धानि. मध्यमपदलोपी इत्यादि भेदाः अपि सन्ति. एतान् सर्वान् अपि वयम् अग्रिमकक्षायां पठामः. अग्रे अहं परश्वः यात्रायां भवामि. अयोध्यां गच्छन् अस्मि किञ्चित् कार्यवशात्, अतः परश्वः अस्माकं कक्षा न भवति. अहं रैल्याने भवामि.